గోవింద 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 గోవింద. ఓం నమో వెంకటేశాయ. శ్రీవారి అనుగ్రహంతో షోడశదిన దీక్షాత్మక కార్యక్రమాన్ని ధర్మగిరి వెంకటేశ్వర వేద విజ్ఞాన పీఠంలో పరిపూర్ణం చేసుకోబోతున్నాం. ఈ కార్యక్రమాన్ని శ్రీవారికి మంగళ నీరాజనాన్ని సమర్పించి శ్రీరామ పట్టాభిషేక సర్గలో ఉన్నటువంటి శ్లోకములతో మూలమంత్ర పూర్వకంగా హవనం చేసి తదుపరి మహాపూర్ణాహుతి, శాత్తుమర ఇటువంటి కార్యక్రమాలతో వేదాశీర్వచనంతో పరిసమాప్తం చేసుకుందాం. ఇప్పుడు ముందుగా శ్రీవారికి మంగళ నీరాజనాన్ని సమర్పణ చేద్దాం. పరమం పదగం సదా పశ్యంతి సూరయః దివేవ చక్షురాదతం తద్విప్రాసో విపన్యహోజాగృలాగం సస్సమింధతే విష్ణోర్య పరమం పదం శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం. మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం. వేద వేదాంత వేద్యాయ మేఘశ్యామలమూర్తయే పుంసాం మోహన రూపాయ పుణ్యశ్లోకాయ మంగళం. లక్ష్మీచరణలాక్షాంగ సాక్షాత్ శ్రీవత్సవక్షసే క్షేమంగళాయ సర్వేషాం శ్రీరంగేశాయ మంగళం. అస్తుస్తే స్తనకస్తూరి వాసనాద్వాసిదోరసే శ్రీహస్తిగిరినాథాయ దేవరాజాయ మంగళం. కమలాభుజ కస్తూరి కర్దమాంకితవక్షసే యాదవాత్రినివాసాయ సంవత్పుత్రాయ మంగళం. నీలాచల నివాసాయ నిత్యాయ పరమాత్మనే సుభద్రా ప్రాణనాథాయ శ్రీజగన్నాథాయ మంగళం. మంగళాశాసన పరే పదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సకృతాయ సుమంగళం. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. ఆచార్యః ప్రాణానాయం యా పూర్వాక్షేపకరోజేతాయాం శుభదితో పూర్వసంకల్పిత ప్రకారేణ శ్రీమద్ రామాయణ అంతర్గత సుందరకాండ హవన అనంతరం యుద్ధకాండే శ్రీ పట్టాభిషేక సర్గ సంపుటిత హవనం హోష్యే. అనుసేన మన్యస్వ అనుమదేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిధ ప్రసువాత్. అథ శ్రీమద్ రామాయణే ఆది కావ్యే యుద్ధకాండే ఏకత్రింశదుత్తరశతతమః సర్గః. శిరస్యంజలిమాదాయ కైకేయ్యానందవర్ధనః బభాజే భరతో జ్యేష్ఠం రామం సత్యపరాక్రమం. ఓం శ్రీం రాం రామాయ నమః స్వాహా. శిరస్యంజలిమాదాయ కైకేయ్యానందవర్ధనః
बभाषे भरतो ज्येष्ठम् रामं सत्यपराक्रमम् ॐ श्रीं राम रामाय नमः स्वाहा नमामि कामाता दत्तं राज्यमिदं मम तद्ददामि पुनस्तुभ्यं यथा तमदा मम ॐ श्रीं राम रामाय नमः स्वाहा मेघान्यस्तान् वृषभेण बलीयसा किशोरवद्गुरुं भारं न वोढुमहमुत्सहे ॐ श्रीं राम रामाय नमः स्वाहा आदिवेगेन महता भिन्नस्येतुरिवक्षरन् दुर्बन्धनमिदं मन्ये राज्यच्छिद्रमसंवृतम् ॐ श्रीं राम रामाय नमः स्वाहा गन्धर्वाश्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे राम तव मार्गमरिन्दमा ॐ श्रीं राम रामाय नमः स्वाहा याचारोपितो वृक्षः जातश्चान्तर्निवेशने महांस्यसुदारोहः महास्कन्धप्रशाखवा ॐ श्रीं राम रामाय नमः स्वाहा शीर्येण पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थम् यस्य हेतोः सरोप्यते ॐ श्रीं राम रामाय नमः स्वाहा एषोपमा महाबाहो तदर्थम् वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वम् भक्तान् भृत्यान्न शाधिः ॐ श्रीं राम रामाय नमः स्वाहा जगदद्याभिषिक्तम् त्वाम् अनुपश्यतु सर्वतः प्रतपन्तमिवादित्यम् मध्याह्ने दीप्ततेजसम् ॐ श्रीं राम रामाय नमः स्वाहा सूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिष्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघवा ॐ श्रीं राम रामाय नमः स्वाहा यावदावर्तते चक्रम् यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय ॐ श्रीं राम रामाय नमः स्वाहा भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निषसादासने शुभे ॐ श्रीं राम रामाय नमः स्वाहा शत्रुघ्नवचनात् निपुणाश्मस्तु वर्धकाः सुखहस्तासु शीघ्राश्च राघवं पर्युपासता ॐ श्रीं राम रामाय नमः स्वाहा पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे ॐ श्रीं राम रामाय नमः स्वाहा स्नातः चित्रमाल्यानुलेपनः महाहवसो रामः तत्सौ तत्र श्रियाज्वलन् ॐ श्रीं राम रामाय नमः स्वाहा विकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः ॐ श्रीं राम रामाय नमः स्वाहा प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तथा चक्रुः मनस्विन्यो मनोहरम् ॐ श्रीं राम रामाय नमः स्वाहा वानरपत्नीनाम् सर्वासामेव शोभनम् चकारयत्नात् कौसल्या प्रहृष्टा पुत्रलालसा ॐ श्रीं राम रामाय नमः स्वाहा शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वाभिचक्राम रथम् सर्वाङ्गशोभनम् ॐ श्रीं राम रामाय नमः स्वाहा मण्डलसङ्काशम् दिव्यम् दृष्ट्वा रथोत्तमम् आरुरोह महाबाहुः रामः सत्यपराक्रमः ॐ श्रीं राम रामाय नमः स्वाहा सुग्रीवो हनुमांश्चैव महेन्द्रसुरसती स्नातो दिव्यनिभैर्वस्त्रैः
जग्मतु शुभकुण्डलौ ॐ श्रीं राम रामाय नमः स्वाहा वराभरणसम्पन्नाः युष्टाः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुका ॐ श्रीं राम रामाय नमः स्वाहा अयोध्यायान्तु सचिवाः राज्ञो दशरथस्य ये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्धवत् ॐ श्रीं राम रामाय नमः स्वाहा विजयश्चैव सुमन्त्रश्चैव सङ्गताः मन्त्रयन् रामवृद्ध्यर्थं नगरस्य च ॐ श्रीं राम रामाय नमः स्वाहा धर्ममेवाभिषेकार्थं जयार्हस्य महात्मनः कर्तुमर्हत रामस्य यज्जन्मङ्गलपूर्वकम् ॐ श्रीं राम रामाय नमः स्वाहा मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितम् नगरानिर्ययुस्तूर्णम् रामदर्शनबुद्धयः ॐ श्रीं राम रामाय नमः स्वाहा युक्तम् सहस्राक्षः रथमिन्द्रयानघः प्रिययो रथमास्थाय रामो नगरमुत्तमम् ॐ श्रीं राम रामाय नमः स्वाहा भरतो रश्मीन् शत्रुघ्नश्चत्रमादते लक्ष्मणोऽग्रजनन्दस्य मूर्ध्नि सम्पर्यवीजयतु ॐ श्रीं राम रामाय नमः स्वाहा वेदञ्जवालव्यजनम् जग्राह पुरतस्थितः अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः ॐ श्रीं राम रामाय नमः स्वाहा सङ्घैस्तदाकाशे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रूषे मधुरध्वनिः ॐ श्रीं राम रामाय नमः स्वाहा शत्रुञ्जयन्नाम कुञ्जरम् पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवकर्षभः ॐ श्रीं राम रामाय नमः स्वाहा सहस्राणि यजुरास्थाय वानराः मानुषम् विग्रहम् कृत्वा सर्वाभरणभूषिताः ॐ श्रीं राम रामाय नमः स्वाहा शब्दप्रणादैश्च दुन्दुभीनाम् च निष्मनैः प्रयजो पुरुषव्याघ्रः ताम्बुरीम् हर्यमालिनी ॐ श्रीं राम रामाय नमः स्वाहा दृष्टे समायान्तम् राघवम् समुदस्सरम् विराजमानम् वपुषा रथेनातिरथम् तदा ॐ श्रीं राम रामाय नमः स्वाहा वर्धयित्वा काकुत्स्थम् रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानम् भ्रातृभिः परिवारितम् ॐ श्रीं राम रामाय नमः स्वाहा ब्राह्मणैश्चैव तथा प्रकृतिभिर्कृतः श्रियाविरुद्धे रामः नक्षत्रैरिव चन्द्रमा ॐ श्रीं राम रामाय नमः स्वाहा पुरोगामिभिस्तूर्यैः कालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैः मङ्गलानीयो वृतः ॐ श्रीं राम रामाय नमः स्वाहा शतञ्जातरूपम् च गावः कन्यास्तुधाद्विजाः नरामोदकहस्ताश्च रामस्य परतो ययुः ॐ श्रीं राम रामाय नमः स्वाहा किञ्च रामः सुग्रीवे प्रभावम् चानिलात्मने वानराणाम् च तत्कर्म राक्षसानाम् च तद्बलम् विभीषणस्य संयोगम् आचचक्षे च मन्त्रिणा ॐ श्रीं राम रामाय नमः स्वाहा वादविस्मयम् जग्मुः अयोध्यापुरवासिनः ॐ श्रीं राम रामाय नमः स्वाहा माने तदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णाम् अयोध्याम् प्रविवेशः ॐ श्रीं राम रामाय नमः स्वाहा पौराः पताकास्ते गृहे गृहे ॐ श्रीं राम रामाय नमः स्वाहा श्वाकादिशतम् रम्यम् आसधारविदुर्गृहम् ॐ श्रीं राम रामाय नमः स्वाहा प्रवीर
जयद्राजसुतः भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः ॐ श्रीं राम रामाय नमः स्वाहा भवनवासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेय्यमभिवाद्य च ॐ श्रीं राम रामाय नमः स्वाहा मद्भवनं श्रेष्ठं साशोकमलिकं महत् मुक्तावैडूर्य संकीर्णं सुग्रीवाय निवेदया ॐ श्रीं राम रामाय नमः स्वाहा तत्त्वजनं श्रुत्वा भरतसत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशमालयम् ॐ श्रीं राम रामाय नमः स्वाहा तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रम् शत्रुघ्नेन प्रचोदितः ॐ श्रीं राम रामाय नमः स्वाहा च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो ॐ श्रीं राम रामाय नमः स्वाहा वर्णान् वानरेन्द्राणां चतुर्णां चतुरोघटान् ततो क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् ॐ श्रीं राम रामाय नमः स्वाहा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुतरानराः ॐ श्रीं राम रामाय नमः स्वाहा मुक्ता महात्मानः वानरा वानरोपमाः उत्पेतुर्गगनं शीघ्रम् गरुडा इव शीघ्रगाः ॐ श्रीं राम रामाय नमः स्वाहा जाम्बवांश्च हनूमांश्च वेगदर्शी च वानराः वृषभश्चैव कलशान् जलपूर्णानधारयन् ॐ श्रीं राम रामाय नमः स्वाहा नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् ॐ श्रीं राम रामाय नमः स्वाहा पूर्वात् समुद्रात् कलशं जलपूर्णमधारयत् सुषेण सत्त्वसम्पन्नः सर्वरत्नविभूषितम् ॐ श्रीं राम रामाय नमः स्वाहा दक्षिणाटूर्णम् समुद्राज्जलमाहरत् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटम् ॐ श्रीं राम रामाय नमः स्वाहा पश्चिमात्तोऽयम् आजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः ॐ श्रीं राम रामाय नमः स्वाहा च जलं शीघ्रम् गरुडानिलविक्रमः आजहार स धर्मात्मा नरः सर्वगुणान्वितः ॐ श्रीं राम रामाय नमः स्वाहा तैर्वानरश्रेष्ठैः आनीतं प्रेक्षजलम् अभिषेकाय रामस्य शत्रुघ्नश्च सचिवैः सह ॐ श्रेष्ठाय स्वर्भ्यश्च निवेदयत् ॐ श्रीं राम रामाय नमः स्वाहा अथ श्रीरामस्य पट्टाभिषेकमहोत्सवघट्टः ॐ श्रीं राम रामाय नमः स्वाहा सप्रयतो वृद्धः वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं निवेशयत् ॐ श्रीं राम रामाय नमः स्वाहा वामदेवश्च जाबालिकास्यपः कात्यायनस्तु यज्ञश्च गौतमो विजयस्तथा ॐ श्रीं राम रामाय नमः स्वाहा रव्याघ्रम् प्रसन्नेन सुगन्धिना शरीरेण सहस्राक्षम् वसवो वासवं यथा ॐ श्रीं राम रामाय नमः स्वाहा ब्राह्मणैः पूर्वम् कन्याभिर्मन्त्रिभिः सदा योधैश्चैवाभ्यषिञ्चन्स्ते सम्प्रहृष्टाः सनैगमैः ॐ श्रीं राम रामाय नमः स्वाहा षोडशरसैर्दिव्यैः दैवतैर्नवधिस्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ॐ श्रीं राम रामाय नमः स्वाहा निर्मितं पूर्वम् किरीटं रत्नशोभितम् अभिषिक्तः पुरायेण
मनुस्तन्दीप्ततेजसम् ॐ श्रीं राम रामाय नमः स्वाहा यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमवन्तायां शोभितायां महाजनैः ॐ श्रीं राम रामाय नमः स्वाहा नानाविधैश्चैव चित्रितायां शोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि ॐ श्रीं राम रामाय नमः स्वाहा पश्चात् वसिष्ठेन महात्मना विद्युद्भिर्भूषणैश्चैव समयोक्ष्यत राघवः ॐ श्रीं राम रामाय नमः स्वाहा तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभम् श्वेतं च बालव्यजनम् सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः ॐ श्रीं राम रामाय नमः स्वाहा ज्वलन्तीं वपुषा काञ्चनीं शतपुष्कराम् राघवाय ददौ वायुः वासवेन प्रचोदितः ॐ श्रीं राम रामाय नमः स्वाहा रत्नसमायुक्तम् मणिरत्नविभूषितम् मुक्ताहारम् नरेन्द्राय ततो शक्रप्रचोदितः ॐ श्रीं राम रामाय नमः स्वाहा गन्धर्वाः नन्दुश्चाप्सरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः ॐ श्रीं राम रामाय नमः स्वाहा भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवो राघवोत्सवे ॐ श्रीं राम रामाय नमः स्वाहा सहस्रशतमश्वानाम् धेनूनाम् च गवान् तथा तदोशतं वृषान् पूर्वम् विजयेभ्यो मनजर्षभः ॐ श्रीं राम रामाय नमः स्वाहा कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महारहाणि च राघवः ॐ श्रीं राम रामाय नमः स्वाहा रश्मिप्रतीकाशाम् काञ्चनीं मणिविग्रहाम् सुग्रीवाय सृजम् दिव्याम् प्रायच्छन्मदर्शभः ॐ श्रीं राम रामाय नमः स्वाहा चित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृजमान् अङ्गदायाङ्गदे ददौ ॐ श्रीं राम रामाय नमः स्वाहा प्रवरजुष्टम् च मुक्ताहारमनुत्तमम् सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् ॐ श्रीं राम रामाय नमः स्वाहा वासुसी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे ॐ श्रीं राम रामाय नमः स्वाहा कण्ठात् हारम् जनकनन्दिनी अवैक्षहरीम् सर्वान् भर्तारम् च मुहुर्मुहुः ॐ श्रीं राम रामाय नमः स्वाहा सम्प्रेक्ष्य प्रभाषे जनकात्मजाम् प्रदेहि सुभगे हारम् यस्य जुष्टासि भामिनी ॐ श्रीं राम रामाय नमः स्वाहा तेजोधृतिर्यशोदाक्ष्यम् सामर्थ्यम् विनयोनयः पौरुषम् विक्रमो बुद्धिः यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय संहारमसिते क्षणा ॐ श्रीं राम रामाय नमः स्वाहा मांस्तेन हारेण शुशुभे वानरऋषभः चन्द्रांशुजगौरेण श्वेताभ्रेण यथाचलः ॐ श्रीं राम रामाय नमः स्वाहा विविधमैन्दाभ्याम् नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः ॐ श्रीं राम रामाय नमः स्वाहा वानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हम् प्रतिपूजिताः ॐ श्रीं राम रामाय नमः स्वाहा भीषणोऽथ सुग्रीवः हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च
रामेणाकृष्टकर्मणा ॐ श्रीं राम रामाय नमः स्वाहा पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम् ॐ श्रीं राम रामाय नमः स्वाहा सर्वे महात्मानम् ततस्ते प्रवगर्षभाः विधृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युमापगन् ॐ श्रीं राम रामाय नमः स्वाहा श्रीवो वानरश्रेष्ठः दृष्ट्वा रामाभिषेचनम् पूजितस्यैव रामेण किष्किन्धाम् प्राविशत्पुरीम् ॐ श्रीं राम रामाय नमः स्वाहा धर्मात्मा सहैर्नेरुदर्शभैः लब्ध्वा कुलधनम् राजा लङ्काम् प्रायाद्विभीषणः ॐ श्रीं राम रामाय नमः स्वाहा राज्यमखिलम् शासन् निहतारिर्महायशाः राघवः परमोदारः यशासपरया मुदा उवाच लक्ष्मणम् रामः धर्मज्ञम् धर्मवत्सलः ॐ श्रीं राम रामाय नमः स्वाहा धर्मज्ञमया सहेमाम् गाम्बूर्वराजाध्युताम् बलेन तुल्यम् मया त्वम् पितृभिर्धृताय ताम् यौवराज्ये दुरमुक्तः स्वा ॐ श्रीं राम रामाय नमः स्वाहा सर्वात्मना पर्यनुमीयमानः यदा न सौमित्रिर्वैति योगम् नियुज्यमानोऽपि च यौवराज्ये ततोऽपि भरतम् महात्मा ॐ श्रीं राम रामाय नमः स्वाहा अम्बरीकाश्वमेधाभ्याम् वाजपेयेन च सकृते अन्यैश्च विविधैर्यज्ञैः अयजत्पार्थिवर्षभः ॐ श्रीं राम रामाय नमः स्वाहा राजन्दसहस्राणि प्राप्य वर्षाणि राघवः तथा समेधानाचक्रे तदस्मान् भूरिदक्षिणा ॐ श्रीं राम रामाय नमः स्वाहा बाहुस्तः महास्कन्धप्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपादयन् ॐ श्रीं राम रामाय नमः स्वाहा राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईदे बहुविधैर्यज्ञैः ज्ञातिबान्धवः ॐ श्रीं राम रामाय नमः स्वाहा पर्यदेवन् विधवाः न च व्यालकृतम् भयम् न व्याधिजम् भयम् नापि रामे राज्यम् प्रशासति ॐ श्रीं राम रामाय नमः स्वाहा भवल्लोकः नानभः कञ्चिदस्पृशतु न च समृद्धा बालानाम् प्रेतकार्याणि कुर्वते ॐ श्रीं राम रामाय नमः स्वाहा मुदितमेवासीत् सर्वो धर्मपरो भवतु राममेवानुपश्यन्तः नाभिहिंसन् परस्परम् ॐ श्रीं राम रामाय नमः स्वाहा वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामयापि शोकाश्च रामे राज्यम् प्रशासति ॐ श्रीं राम रामाय नमः स्वाहा रामो रामो राम इति प्रजानामभवन् कथाः रामभूतम् जगदभूत् रामे राज्यम् प्रशासति ॐ श्रीं राम रामाय नमः स्वाहा पुष्पाणि नित्यफलाः सर्वस्कन्धविस्तृताः काले वर्षे च पर्जन्यः सुखस्पर्शश्च मारुतः ॐ श्रीं राम रामाय नमः स्वाहा ब्राह्मणाः क्षत्रियावैश्याः शूद्रा लोभविवर्जिताः सकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः ॐ श्रीं राम रामाय नमः स्वाहा प्रजा धर्मरताः रामे शासनावृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः ॐ श्रीं राम रामाय नमः स्वाहा वर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयतु ॐ श्रीं राम रामाय नमः स्वाहा यशस्यमायुष्यम्
राज्ञाञ्च विजयावहम् आदिकाव्यमिदम् वार्षम् पुरा वाल्मीकिना कृतम् यः पठेत् शृणुयाल्लोके नरः पापात् विमुच्यते। ॐ श्रीं रां रामाय नमः स्वाहा। कामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीं विजयते राजा रिपुंश्चाप्यतिष्ठति। ॐ श्रीं रां रामाय नमः स्वाहा। राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेनैव कैकेयी जीवपुत्रास्तुधाश्रियः भविष्यन्ति सुतानन्दाः पुत्रपौत्रसमन्विताः। ॐ श्रीं रां रामाय नमः स्वाहा। रामायणमिदम् दीर्घमायुश्च विन्दति रामस्य विजयम् चैव सर्वमकृष्टकर्मणः। ॐ श्रीं रां रामाय नमः स्वाहा। काव्यम् आर्षम् वाल्मीकिना कृतम् श्रद्धानो जगदोधः दुर्गामितिरत्यसौ। ॐ श्रीं रां रामाय नमः स्वाहा। आगमम् प्रवासान्ते लभते चापि बान्धवैः साधितांश्च पदान् सर्वान् प्राप्नुयादिह राघवान्। ॐ श्रीं रां रामाय नमः स्वाहा। रामेण सुराः सर्वे प्रीयन्ते सम्प्रसृण्वताम् विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै। ॐ श्रीं रां रामाय नमः स्वाहा। महीं राजा प्रवासी स्वस्तिमान् भजेत् श्रियोरजस्वला श्रुत्वा पुत्रान् सूर्योत्तमान्। ॐ श्रीं रां रामाय नमः स्वाहा। पूजयंश्च पठेदेवम् इतिहासम् पुरातनम् सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात्। ॐ श्रीं रां रामाय नमः स्वाहा। नित्यम् श्रोतव्यम् क्षत्रियैर्द्विजात् ऐश्वर्यम् पुत्रलाभश्च भविष्यति न संशयः। ॐ श्रीं रां रामाय नमः स्वाहा। रामायणमिदम् कृष्णम् शृण्वतः पठतः सदा प्रीयते सततम् रामः स हि विष्णुः सनातनः। ॐ श्रीं रां रामाय नमः स्वाहा। देवो महाबाहुः हरिर्नारायणः प्रभुः साक्षात् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते। ॐ श्रीं रां रामाय नमः स्वाहा। कुटुम्बवृद्धिम् धनधान्यवृद्धिम् श्रियश्च मुख्याः सुखमुत्तमम् च श्रुत्वा शुभम् काव्यमिदम् महार्थम् प्राप्नोति सर्वाम् भुविजार्थसिद्धिम्। ॐ श्रीं रां रामाय नमः स्वाहा। आयुष्यमारोग्यकरम् यशस्यम् सौभ्रातृकम् बुद्धिकरम् सुखम् च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमृद्धिकामैः। ॐ श्रीं रां रामाय नमः स्वाहा। पुरावृत्तम् आख्यानम् भद्रमस्तु वः प्रव्याहरत विश्रद्धम् बलम् विष्णोः प्रवर्धताम्। ॐ श्रीं रां रामाय नमः स्वाहा। सर्वे दुष्यन्ति गहनात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा। ॐ श्रीं रां रामाय नमः स्वाहा। रामस्य ये चेमाम् संहिताम् ऋषिणा कृताम् लेखयन्ति नराः तेषाम् वासस्त्रिविष्टपे। ॐ श्रीं रां रामाय नमः स्वाहा। रामस्य ये चेमाम् संहिताम् ऋषिणा कृताम् लेखयन्ति नराः तेषाम् वासस्त्रिविष्टपे। ॐ श्रीं रां रामाय नमः स्वाहा। श्रीमद् रामायणे आदिकाव्ये युद्धकाण्डे श्रीरामपट्टाभिषेको नाम 31 सर्गः। श्रीं रां रामाय नमः स्वाहा। श्रीरामस्तुतिः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ श्रीं
राम रामाय नमः स्वाहा बलश्रुतिः बुद्धिर्बलम् यशोधैर्यम् निर्भयत्वमरागिता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ॐ श्रीं राम रामाय नमः स्वाहा श्री हनुमते नमः। क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव। नारायण नमोऽस्तु ते। ॐ श्रीं राम रामाय नमः स्वाहा भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ श्रीं राम रामाय नमः स्वाहा। मङ्गलम् श्रियकान्ताय कल्याणनिधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। राम रामाय रामाय नमः स्वाहा। ॐ भूस्वाहा ॐ भुवस्वाहा ॐ सुवस्वाहा ॐ भूर्भुवस्सुवस्वाहा। प्रातः काले अग्निहाराधन हवन कर्मणि मध्ये परिवार ऋसूक्तेन होमं होष्यामि तदनन्तरं परिवार होमं होष्यामि। मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभुविं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलं स्वाहा। मृषयेवेदकं सर्वं यद्भूतं यश्च भव्यम् उदामृतत्वस्येषामः यदन्नेनाधिरोहति स्वाहा। एतावानस्य महिमा अतोऽध्यायश्च पूरुषः पादोऽस्य पादोऽस्य विश्वभूतानि कृपादस्यामृतन्ति स्वाहा। कृपादार्धपदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जक्रामद शासनानसरे अभिस्वाहा। तस्मात् विराटजायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चात् भूमिपदो पुरस्वाहा। यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीराज्यम् ग्रीष्म युध्वस्वरद्धभिस्वाहा। सप्तास्यासन्परिदयः त्रिसप्तसमिदः कृताः देवा यज्ञम् तन्वाणाः अभद्रम् पुरुषम् स्वाहा। तं यज्ञं बर्हिणि प्रोक्षन् पुरुषम् जातमकृतः तेन देवाजयन्त साध्यार्षयश्च ये स्वाहा। तस्मात् यज्ञात् सर्वहुतः सम्भृतं वृषराज्यम् पशोगस्तागश्चक्रे वायव्यान् हार्यान् ग्राम्याश्च ये स्वाहा। तस्मात् यज्ञाः सर्वहुतः सामान्यजज्ञरे छन्दागुंसजज्ञरे तस्मात् यस्तस्मादजायत स्वाहा। तस्मादस्मा अजायन्त एके च भजाततः गावो यज्ञरे तस्मात् तस्मात् जाता अजावय स्वाहा। यत्पुरुषम् यदतः कथिताप्यकल्पयन् मुखम् किमस्य कौ बाहो का भूरोपादावुच्यते स्वाहा। ब्राह्मणो
तस्य मुखमासीत् बाहुराजन्यकृतः ओरोदस्य यद्वैश्यः पद्भ्यागं सोत्रा अजायत स्वाहा चन्द्रमा मनसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत स्वाहा आभ्यासेदन्तरिक्षम् श्रेष्ठाद्योः समवर्तत अभ्याम् भूमिर्दशश्रोत्राय तदा लोकागम् अकल्पयन् स्वाहा पुरुषं महान्तम् आदित्यवर्णम् तपसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते स्वाहा धाता पुरस्तात् जमुदा जहार चक्रप्रविद्वान् व्रजदश्चरस्रः तमेवं विद्वान् हृदय भवति नान्यः पन्था अजनाय विद्यते स्वाहा यज्ञेन यज्ञमयनन्द देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानस्तजन्ते यत्र पूर्वे साध्यात् सन्ति देवा स्वाहा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ नारायणाय विद्महे ॐ नारायणाय स्वाहा रुद्राय सपरिवाराय स्वाहा सर्वेभ्यः देवेभ्यः सपरिवारेभ्यः स्वाहा छन्दोभ्यः सपरिवारेभ्यः स्वाहा वेदेभ्यः सपरिवारेभ्यः स्वाहा ऋषिभ्यः सपरिवारेभ्यः स्वाहा गन्धर्वेभ्यः सपरिवारेभ्यः स्वाहा सरीसृपेभ्यः सपरिवारेभ्यः स्वाहा यक्षेभ्यः सपरिवारेभ्यः स्वाहा अप्सरोभ्यः सपरिवारेभ्यः स्वाहा मासादिभ्यः सपरिवारेभ्यः स्वाहा ऋतुभ्यः सपरिवारेभ्यः स्वाहा अयनेभ्यः सपरिवारेभ्यः स्वाहा वत्सरेभ्यः सपरिवारेभ्यः स्वाहा सर्वाभ्यः देवीभ्यः सपरिवाराभ्यः स्वाहा द्वीपेभ्यः सपरिवारेभ्यः स्वाहा समुद्रेभ्यः स्वाहा ॐ नमो नारायणाय अग्नये स्विष्टकृते स्वाहा अग्नये स्विष्टकृत इदम् अतिर्ममुग्गुस्ताः अनुमतिर्मुग्गुस्ताः देवसविदप्रासाभिः आचार्यः प्राणानायम्या पूर्वोक्तसङ्कल्पितप्रकारेण अस्मिन् हवनकर्मणि मध्ये सम्भावित मन्त्रलोपतन्त्रलोपनियमलोपश्रद्धालोप सर्वप्रायश्चित्त हवनं होष्ये अतिरेण मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा वोषणप्राय परमेट्यात्मने वासुदेवाय स्वाहा ओम शोभनोपराय परमेष्ठात्मने वासुदेवाय स्वाहा ओषणोपराय परमेट्यात्मने वासुदेवाय स्वाहा शोभनोपराय परमेष्ठात्मने वासुदेवाय स्वाहा ओ यानोपराय पुरुषात्मने रङ्गरसनाय स्वाहा यामनोपराय पुरुषात्मने रङ्गरसनाय स्वाहा ओ यानोपराय पुरुषात्मने रङ्गरसनाय स्वाहा यामनोपराय पुरुषात्मने रङ्गरसनाय स्वाहा ओ राणोपराय विश्वात्मने प्रद्युम्नाय स्वाहा यामनोपराय विश्वात्मने प्रद्युम्नाय स्वाहा ओ राणोपराय विश्वात्मने प्रद्युम्नाय स्वाहा यामनोपराय विश्वात्मने प्रद्युम्नाय स्वाहा ओ वाणोपराय निवृत्त्यात्मने अनिरुद्धाय स्वाहा यामनोपराय वृद्धात्मने अनिरुद्धाय स्वाहा ओ वाणोपराय निवृत्त्यात्मने अनिरुद्धाय स्वाहा यामनोपराय वृद्धात्मने अनिरुद्धाय स्वाहा ओ लान्नोपराय सर्वात्मने श्रीमते नारायणाय स्वाहा यामनोपराय सर्वात्मने श्रीमते नारायणाय ओ लान्नमः पराय सर्वात्मने श्रीमते नारायणाय स्वाहा यामनोपराय सर्वात्मने श्रीमते नारायणाय स्वाहा ओम अतो देवा वन्दनो यदो विष्णुर्विजक्रमे ओम इदं विष्णुर्विजक्रमे त्रेधानतदेवतम् ओम त्रीणि पदा विजक्रमे विष्णुर्गोपादाभ्यः ओम विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पसे ओम तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः ओम तद्भिः प्रासो विभन्यपूजा गृवागं सस्समिन्धते ओम नारायणाय विद्महे वासुदेवाय धीमहि अष्टाग्रेण अष्टोवानं जुहुयात् अनुमतेन्वमुग्गुस्ताः सरस्वतेन्वमुग्गुस्ताः देवसविदप्रासाभिः आचार्यः प्राणानायम्या पूर्वोक्तसङ्कल्पितप्रकारेण श्रीमद्गलाण्डकोटिब्रह्माण्डनायकस्य श्रीमालकस्य अर्चावतारस्वरूपस्य जगत्कुटुम्बिनः जगत्संरक्षणार्थं लीलया वडेनस्य श्रीभूमनीला पद्मावती अर्मेल्मङ्गासमेत श्री श्रीनिवासस्वामिनः रूपान्तरभूतस्य
శ్రీ సీతా లక్ష్మణ భరత శత్రుఘ్న హనుమత్ సమేత శ్రీ రామచంద్ర స్వామినః దివ్య అనుగ్రహేణ లోక కళ్యాణార్థం యోగక్షేమార్థం రాజరాష్ట్రాభివృద్ధ్యర్థం షోడశదిన సుందరకాండ పారాయణ మంత్రానుష్ఠాన జపతర్పణ హవన పూర్వక కర్మణి సమాప్తి దివసే ప్రాతఃకాలే హోమసాద్గుణ్యార్థం సకల దేవతా తృప్త్యర్థం మహాపూర్ణాహుతి హవనం ఆచార్య స్నేహస్తేన హోష్యే అదిరేను మన్యస్వ అనుమదేను మన్యస్వ సరస్వదేను మన్యస్వ దేవసవిద పృసువాత్ ఆచార్యః ఉత్థాయ పూర్ణాహుతిం చరేత్. వాద్యం ఏకం త్రీణి చత్వారి పంచ షట్ సప్త అష్టౌ నవ దశ ఏకాదశ ద్వాదశ సప్తదే అగ్నే సమిధ సప్త జిహ్వాత్ సప్తర్షయః సప్తధామః ప్రియాణి సప్తహోత్రాత్ సప్తధాత్వా యజంతి సప్తయోనీరాభరణస్వాఘృతేన ఇదం విష్ణుర్విచక్రమే త్రేధాని దదే పదం సమూఢమస్య వాగుం శురే స్వాహా జుహోతి సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతిః అస్యామేవ ప్రతిష్ఠతి స్వాహా. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ స్వాహా. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం పశోర్ధారాన్ జుహోతి పశోర్మేధారా సరతి వా ఏషాహూయతే ఘృతస్య వా ఏన మేధాధారామిస్మిన్ లోకే పిన్వమానోపతిష్ఠత ఆజ్ఞేన జుహోతి తేజోమాజ్ఞం తేజోపశోర్ధారా తేజసైవ మై తేజోపరుంధే కామా వై పశోర్ధారా కామానేవావరుంధే. పృథివీ శాంతా సాగ్నినా శాంతా సామే శాంతా సుజగో సమయత్ శాంతం తద్వాయునా శాంతం తన్మే శాంతగో శాంతా సాదిత్యేన శాంతా సామే శాంతా సుజగో సమయత్. పృథివీ శాంతిరంతరిక్షం శాంతిర్నక్షత్రాణి శాంతిరాపశాంతిర్వోషధయః శాంతిర్వనస్పతయః శాంతిర్పురుషः శాంతిర్బ్రహ్మ శాంతిర్బ్రాహ్మణः శాంతిర్తిరేవ శాంతిర్శాంతిర్మే అస్తు శాంతిః.
ఓం యువం వస్త్రాని పివసాపసాదే యవోరశ్చిత్రా మందవో అసర్గా మంత్రదాని విశ్వావరుణాసజేతే స్వాహా ఓం దాశరథాయ విద్మహే సీతావల్లభాయ ధీమహి తన్నో రామః ప్రచోదయాత్ స్వాహా ఓం జనకాత్మజాయ విద్మహే రామపత్నీ చ ధీమహి తన్నః సీతా ప్రచోదయాత్ స్వాహా ఓం దాశరథాయ విద్మహే రామానుజాయ ధీమహి తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహా ఓం దాశరథాయ విద్మహే రామానుజాయ ధీమహి తన్నో భరత ప్రచోదయాత్ స్వాహా ఓం దాశరథాయ విద్మహే రామానుజాయ ధీమహి తన్నః శత్రుఘ్న ప్రచోదయాత్ స్వాహా ఓం ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్ స్వాహా महापूर्णाहुति मुहूर्तस्व मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां शुभ अनुकूल्यं भूयादिति भवन्तो महान्तो न गृह्णन्तु राजराष्ट्राभिवृद्ध्यर्थं वर्मणा परिशिष्ट्या बलाय कवचाय हुं प्राय लोहितवर्णाय गट्टिमेलं बोलो रामचंद्र भगवान की ओम नमो भगवते गोविंद वासुदेवाय बौषट् गोविंद गोविंद अग्निस्तंभगवन्तं यथा शक्ति उपचारान् जुहुयात् अर्घ्यमिदं ग्रहाण स्वाहा पाद्यमिदं ग्रहाण स्वाहा आचमनिदं ग्रहाण स्वाहा स्नानमिदं ग्रहाण स्वाहा गन्धं ग्रहाण स्वाहा पुष्पमिदं ग्रहाण स्वाहा मिदं ग्रहाण स्वाहा दीपमिदं ग्रहाण स्वाहा पारान् ग्रहाण सोम आयाह्यग्ने भूर्भुवस्सुव स्वाहा वन्देवानां बृहद्रजातवेदो हुतासन भगवन्तं मामाहिगं से स्वाहा उत्तिष्ठपुरुषहरिरपिङ्गलजयन्द्रविनं प्रयच्छ स्वाहा पदनं च क्षेत्रे भूर्भुवस्सुव स्वाहा अजितेन्वमग्रस्ताः अनुमतेन्वमुक्तस्थाः स्वदेन्वमग्रस्ताः देवसमिदप्रासामि नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नम आहवनीयाय महावेद्यै आण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे वर्गापवर्गरूपाय यज्ञेशाय नमो नमः केशाच्युत गोविन्द माधवानन्त केशव कृष्ण विष्णो हृषिकेशवासुदेव नमोऽस्तु ते पूर्णान्तं हवनं किन्मया कृतं द्रव्यहीनं क्रियाहीनं मन्त्रहीनं भक्तिनं सर्वं क्षम्यतां देवदीनं मामात्मसात् कुरु पितोऽसि विभो भक्त्या होमेनानलमध्यगा होमद्रव्येषु यद्वीर्यं तदिदं चात्मसात् दत्त्वा विहितं यथा शक्ति यथा विधि आराधनं देवेनं पुरुषोत्तमा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावा करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि चक्रधरं देवं किरीटादिविभूषितम् अग्निमण्डलमध्यस्थं ध्यायेत् यज्ञपतिं हरिम् आचार्यः साष्टाङ्गं प्रणम्य प्रवरमुच्छरे सर्वं श्रीकृष्णार्पणमस्तु स्खलितपादानां भूमिरेवावलम्बनम् त्वयि विप्रतिपन्नानां त्वमेव शरणं विभो अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासोऽहमिति मामत्वा क्षमस्व पुरुषोत्तमा ॐ अग्नेन सुभधाराये अस्मान् विश्वानि देववजुनानि विद्वान् याध्यस्मज्जुहरानमेन भोजिष्ठार्थे नमभुक्तिं विधेम प्रभशुक्राय भानवे भरद्वकं हव्यं मतिं चाग्नये तपोदं या देव्याजमानुषाय न गस्यन्तर्विस्मान् जिघाति अध्यागिरा मतयो देवयन्तिरग्नेयन्ति द्रविणं वीक्षमाणाः कुशेन्द्रशकं सप्रतीकम् अग्नेर्तमस्मद्युजोत् अग्ने त्वं वारयानं यो अस्मान् भक्तिभिरति दुर्गानि विश्वा
వరుణ సమీక్షా యమో రాజా ప్రమృణాభిపునాదుమా తదవేదామోర్జయంధ్యా పునాదు దుష్టభోజస్సుభితముగ్రవీరం ఇంద్రస్తోమేన వంచరసేన మధ్యమిదం వాతేన సగరేణ రక్షా ఓం తద్విష్ణోః పరమం పదగోదాభవంతి సూరయః దివేవ చక్షురాదనం తద్విప్రసోభిపన్యః జాగృవం సస్సమిందదే విష్ణోర్యత్ పరమం పదం శ్రియః కాంతాయ కళ్యాణనిధయే నిధయేర్థినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం శ్రీవైకుంఠవిరక్రాయ మహనీయ గుణాత్మనే చక్రవర్తితనోజాయ సార్వభౌమాయ మంగళం వేదాంతవేద్యాయ మేఘశ్యామళమూర్తయే పుంసాం మోహన రూపాయ పుణ్యశ్లోకాయ మంగళం లక్ష్మీధరాం శ్రీవక్రవక్ క్షేమంగరాయ సర్వేషాం శ్రీరంగేశాయ మంగళం అస్తుత్రే ధనగస్తూరే వాసనాద్వాసిదూరసే శ్రీహస్తగిరినాథాయ దేవరాజాయ మంగళం అలాకుజకస్తూరే గర్ధమాంగితవక్షసే యాదవాద్రినివాసాయ సంతర్కృతాయ మంగళం జలనివాసాయ నిత్యాయ పరమాత్మనే సుభద్రా ప్రాణనాదాయ శ్రీజగన్నాథాయ మంగళం చిష్టమాలికా బంధగంధబంధరజిష్టమే చిత్తనోదాయై గోదాయై నిత్యమంగళం కళాశాసనపరేర్మదాచార్య పురోగమై సర్వేశ్చ పూర్వే ఆచార్యై సకృదాయాస్తు మంగళం ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. ఓం నమో వెంకటేశాయ. శ్రీవారి దివ్యానుగ్రహంతో షోడశ దిన దీక్షాత్మక శ్రీమద్ సుందరకాండ పారాయణలో చివరి రోజు కార్యక్రమం మహాపూర్ణాహుతితో పరిసమాప్తం కాబోతోంది. శ్రీమద్ సుందరకాండ తతః అని ప్రారంభమైంది. తతో రావణనీతాయా అని చివరికి కూడా తతః అనే పదంతోనే పరిసమాప్తమైంది. ఇది కేవలం గాయత్రీ మంత్రం యొక్క పరమార్థం. అమ్మవారు సీతాదేవి అంటే మహాశక్తి స్వరూపిణి కాబట్టి ఆ గాయత్రీ మంత్రార్థం అంతా కూడా ఇక్కడ శ్రీమద్ రామాయణంలో వ్యాఖ్యానింపబడింది. అంతేకాకుండా ఈ రోజున శ్రీరామ మహాసామ్రాజ్య పట్టాభిషేక సర్గంతా కూడాను పారాయణ చేసి ఆ శ్లోకములతోటి మూలమంత్ర సంపుటితో హవనం కూడా చేయటం జరిగింది. రామచంద్ర ప్రభువునే ఆ రాజ్యంలో అందరూ కూడాను స్మరించుకున్నారు. ఈనాటికి కూడా మనం అందరం స్మరిస్తున్నాం. అందుకనే అక్కడ అందరం మనం ప్రార్థించింది ఏమిటి అంటే బలం విష్ణో ప్రవర్ధతాం. విష్ణు అంటే వ్యాపకమైనటువంటి సర్వవ్యాపకమైనటువంటి పరబ్రహ్మ స్వరూపం అన్నమాట. కాబట్టి సర్వవ్యాపకమైనటువంటి పరమాత్మ సర్వత్రా అందరినీ కూడాను రక్షించాలి, కాపాడాలి అనేటువంటి ఉద్దేశంతో బలం విష్ణు ప్రవర్ధతాం అని మనం ప్రార్థించడం జరిగింది. అలాగే సమస్తము కూడా రామమయమైపోయిందిట. రామో రామో రామ ఇతి ప్రజానామభవన్ కథాః రామభూతం జగదభూత్ రామే రాజ్యం ప్రశాసతి. ఆ 60,000 సంవత్సరాలు దశరథ చక్రవర్తి తపస్సు చేసి అశ్వమేధయాగం చేసి పుత్రకామేష్టి చేస్తే రామచంద్ర ప్రభువు, ఎందుకంటే సాక్షాత్తు మహావిష్ణువు రామచంద్రుడైతే ఆదిశేషుడు లక్ష్మణస్వామి, అలాగే శంఖచక్రములు భరత శత్రుఘ్నులు, పరిపూర్ణమైనటువంటి అవతారం శ్రీరామావతారం అన్నమాట. అందువల్ల నుంచే ఓం శ్రీం రామ్ రామాయ నమస్వాహ అని మనం ఆ యొక్క మంత్రాన్ని చెప్తూ సంపుటీకరణతో ఆ శ్లోకములన్నీ కూడా మనం చక్కగా చదవటం, పారాయణ చేయటం, మూలమంత్రానుష్ఠానం అవన్నీ కూడా జరిగినాయి.
అటువంటి 60,000 సంవత్సరాలు తపఃఫలమైనటువంటి రామచంద్ర ప్రభువు ఎన్ని సంవత్సరాలు రాజ్యం చేశాడు అంటే దశవర్ష సహస్రాణి దశవర్ష శతాని చ రామో రాజ్యముపాసిత్వ బ్రహ్మలోకం సగచ్చతి అని. ఆయన పరబ్రహ్మస్వరూపం, మళ్ళా బ్రహ్మలోకానికి వారు వెళ్ళారు. అటువంటి మహత్తరమైనటువంటి శ్రీమద్ రామాయణాంతర్గత శ్రీమద్ సుందరకాండ షోడశ దిన పారాయణ చేసి శ్రీవారిని మనం ప్రార్థించాం, రామచంద్ర ప్రభువుని ప్రార్థించాం. లోకా సమస్తా సుఖినో భవంతు, సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిత్ దుఃఖమాప్నుయాత్ అనేటటువంటి తిరుమల తిరుపతి దేవస్థానం యొక్క సంకల్పం నెరవేరాలి, శ్రీవారి అనుగ్రహం పరిపూర్ణంగా ఉండాలి అని మరొక్కసారి మనం ప్రార్థిస్తాం. అందరం కూడా ధర్మము నిరంతరం అభివృద్ధిలో ఉండాలి అని మరొక్కసారి ప్రార్థన చేద్దాం. ధర్మస్య జయోస్తు, అధర్మస్య ప్రాణిషు విశ్వస్య గవాం. శ్రీమద్ రమారమణ గోవింద, ఏడుకొండలవాడ వెంకటరమణ గోవింద. జై శ్రీరామ్, జై శ్రీరామ్, జై జై శ్రీరామ్. ఓం నమో వెంకటేశాయ.